अभिवीरो अभिसतवासहो चैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः पितनाकाडयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पति दक्षिणा जयः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्ति नामरुतो जन्त्वब्रह्मा इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुतागुं सर्द उग्रह्मा महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्तात उदरिखयमघवन्नायुधानुसत्त्वनां मामकानां मनागुंसि उद्वित्रहन् वाजिनानुद्रतानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते गुद्वदे कुस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेव अवताहवेखु अमेकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानपवे परेहि अभिप्रेहि निर्दहर्षु शोकैरन्देन मित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्यस्व मामेकां कञ्चनोचिखः प्रेता जयता नर इन्द्रो वः सर्मज्छतु उग्रा वः सन्तु बाहवो नाधिक्या यथा सथ असौ जासेना मरुतः परेखामुद्यैति न ओजसा स्पदमाना ताङ्गुहत तमसा पभृतेन जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मज्छतु विश्वाः शर्मज्छतु मर्माणि ते वर्मणाक्षादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवमदन्तु हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधद्यपतावविहृतं वातजूतो जो अविरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उद्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरन्यन्तं अनु त्वं वरुण पश्यसि दैव्यावद्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजयगुं समञ्जाते तं प्रत्नधायं वेनश्चितरं देवानां तं प्रत्नधा पूर्वधा विश्वते मथा ज्येष्ठता तिम्बरैकदगुं स्वर्विदं प्रतीचीनं वृजनन्दो हसे धुनिमासुञ्जयन्तमनुया सुपदसे अयं वेनश्चोदयत्कृष्णिगर्वा ज्योतिर्जरायुर्रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन् न विपरामतिभिरिहन्ति चित्रं देवानामुदगाधनेकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आनयिडाभिर्विदते सुस्वस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदभिपित्वे मणिका जगच्च विद्रहन्नुदगा अभिसूर्या सर्वन्तरिन्धते वसि तारणिर्विश्वदशतो ज्योतिकृदसि सूर्या विश्वमाभासि रोदनं मातः सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तहरितः सदस्तादात्रात्रिवासस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्ते अनन्तमन्यदुसदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति
असि सूर्यवरादित्यमः असि महस्ते सतो महिमा पनश्यते धा देवमः असि सूर्यस्रवसा महा असि सत्रा देवमः असि मन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवध्यात तन्नो मित्रो वरुणो मा महन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ भूर्भुवः स्वः।